పేరు ఎం మహిమాన్విత. ట్వింకిల్ కిడ్స్ స్కూల్లో నేను 6వ తరగతి చదువుతున్నాను. గణపతి ప్రార్థన. ఓం గణానాం త్వా గణపతగం హవామహే కవిం కవీనాముపవస్తవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामा विघ्रियवतु. गणेशाय नमः. सरस्वत्यै नमः. श्री गुरुभ्यो नमः. हरि ओम. श्री अर्थनारायण सूक्तमु. ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षुभिर्यजत्राः स्थिरैरङ्गैः यसेव देवहितं यदायुः. स्वस्ति न इन्द्रो रुद्रसवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न साष्टो अनिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु. ओम हरि ओम. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवध्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अगोचरात्तात् अवदक्षिणात्तात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगतिदं तत्तो जायते सर्वं जगतिदं तत्तस्तिष्ठति सर्वं जगतिदं तैलयमेष्यति सर्वं जगतिदं त्वयि प्रत्येति. त्वं भूमिरापो अनलो अनिलो नभः त्वं चत्वारिवात्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहात्रयातीतः त्वं मूलाधारतिसोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूद्भवस्वरो गणादीं पूर्णमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवम् अनुस्वरूपं गकार पूर्वरूपम् अनुस्वारशान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं सन्धिता सन्धिः सैषा गणेश विद्या गण ऋषिः नित्युद्गायत्री छन्दः गणपतिर्देवता. ओम गं गणपतये नमः. ओम शांति शांति शांतिः. श्री सूक्तम्. ओम हरि ओम. नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि. ओम हिरण्यवर्णां हरिणीं सुवर्णरजतश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वान्धदमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी दृशतां कांसोऽस्मितां हिरण्यप्राकारमाद्वां ज्वलन्तीं तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिहोपक्वये शीर्षम् आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवा वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भाग्यलक्ष्मी उपैतु मां देवसखः कीर्तिश्च मनिनासः प्रादुर्भूतोऽचिराश्चेऽस्मिन् कीर्तिमृद्धिं ददातु मे शुक्तिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहं वर्षन्तु देविभावरी विदोऽभ्यस्य विद्युतः रोगन्तु सर्वबीजान्यव ब्रह्मा विशोचहि. ओम विष्णुपत्नीश धीमहे महादेवाय धीमहे. ओम
ధన్యవాదాలు.